अथ श्री सत्यनारायण व्रत कथा चतुर्थोऽध्यायः। श्रीसूत उवाच आसीदुल्कामुखो नाम नृपतिर्बलिलाम्बरः जितेन्द्रियः सत्यवादी ययौ देवालयं प्रति दिने दिने धनं दत्त्वा द्विजान् सन्तोषयत् सुधे भार्या तस्य प्रमुग्धा च सरोजवदना सती भद्रशीला नदी तीरे सत्यस्य व्रतमाचरत् एतस्मिन्नन्तरे तत्र साधुरेकः समागतः वाणिज्यार्थं बहुधनः रत्नाद्यः परिपूरितः धनं संस्थाप्य तत्तीरे जगाम स तटं प्रति दृष्ट्वा स व्रतिनं भूपं प्रपच्छ विनयान्वितः साधुर्वाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतं राजोवाच पूजनं क्रियते साधो विष्णोरतुलतेजसः व्रतं च स्वजनैः सार्धं पुत्राद्यावाप्तिकाङ्क्षया प्रत्युवाच ततो नत्वा राजानं मधुरं वचः सर्वं कथय मे राजन् व्रतमेतत् करोम्यहं ममापि सन्ततिर्नास्ति एतस्मात् जायते ध्रुवं ततो निवृत्य वनिज्यात् सानन्दो गृहमागतः भार्यायै कथितं सर्वं व्रतं सन्ततिदायकं तदा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् अल्पकाले गते तस्य भार्या लीलावती सती गर्भयुक्तानन्दचित्ता भवद्धर्मपरायणा पूर्णे गर्भे ततो जाता बालिका चाति निर्मला दिने दिने वर्धमाना शुक्लपक्षे यथा शशि ततो वनिकसुतायाश्च जातकर्म समाचरत् नाम्ना कलावती चेत् तन्नामकरणं कृतं ततो लीलावती प्राह स्वामिनं मधुरं वचः करोषि न किमर्थं वै पुरा संकल्पितं व्रतं साधुर्वाच विवाह समये हास्या करिष्यामि व्रतं प्रिये इति भार्यां समाश्वास्य जगाम नगरं प्रति ततः कलावती कन्या बवृधे पितृवेश्मनि दृष्ट्वा कन्यां ततः साधु नगरे सखिभिः सह मन्त्रयित्वा द्रुतं दूतं प्रेषयामास धर्मवित् विवाहार्थं च कन्यायाः वरं श्रेष्ठं विचारय तेनाज्ञप्तश्च दूतोऽसौ काञ्चनं नगरं ययौ तस्मादेकं वणिक्पुत्रं समादायागतो हि सः दृष्ट्वा तु सुन्दरं बालं वणिक्पुत्रं गुणान्वितं ज्ञातिभिः बन्धुभिः सार्धं परितुष्टेन चेतसा दत्तवान् साधुराहूय कन्यां तस्मै विधानतः ततो भाग्यवशात् तेन विस्मृतं व्रतमुत्तमं विवाह समये तस्यास् तेन रुष्टोऽभवत् प्रभु ततः कालेन नियतो निज कर्म विशारदः वनिज्याकाङ्क्षया शीघ्रं जामात्री सहितो वणिक् रत्नसारपुरे रम्ये गत्वा सिन्धु समीपतः वनिज्यमकरोत्सादो जामात्रा श्रीमता सह एतस्मिन्नेव काले तु सत्यनारायणः प्रभो भ्रष्टप्रतिज्ञमालोक्य शापं तस्मै प्रदत्तवान् दारुणं कठिनं चास्य महदुःखं भविष्यति एतस्मिन्नेव दिने राज्ञो धनमादाय तस्करः तेनैव वर्तमानायातः पृष्ठदेशे विलोकयन् तत्पश्चात् धावकान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव स तु शीघ्रमलक्षितः ततो दूताः समायाता यत्रासीत् सज्जनो वणिक् दृष्ट्वा नृपधनं तत्र बद्ध्वा नीतो वणिक्सुतौ
हर्षयुक्ता धावमान उचूर नृप समीपतः तस्करौ द्यौ समानीतौ विलोक्या ज्ञापय प्रभो तेन ज्ञप्तस्ततः शीघ्रं दृढं बद्ध्वा तु तावुभौ स्थापयामास तौ दुर्गे कारागारे विचारतः। इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रत कथायां चतुर्थोऽध्यायः।